हरे नमः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। ओम तन्निष्ठस्य मोक्षोपदेशात् ओम चतुर्षु न इत्यनुवर्तते तैत्तरीयके असद्वा इदमग्र आसीत् ततो वै सदजायत तदात्मानं स्वयं अकुरुत इत्यारभ्य यदा ह्येव एष एतस्मिन्न दृश्ये अनात्मे निरुक्ते अनिलयने अभयं प्रतिष्ठां विन्दते अतसो अभयं गतो भवति यदा ह्येव एष एतस्मिन् उदरमन्तरं कुरुते अत तस्य भयं भवति इति प्रपञ्चिते इति प्रपञ्चातीते वेदवाच्ये विश्वकर्तरि तस्मिन् परब्रह्मणि परिनिष्ठितस्य विमुक्तिकथनात् न सः गौणः तस्य गौणत्वे तद्भक्तस्य मुक्तिं न ब्रूयात्। निर्गुणः परमात्मा तस्य अनुवृत्त्या मोक्षः स्मर्यते। हरिर्हि निर्गुणः साक्षात् पुरुषः प्रकृतेः परः स सर्वदृक् उपद्रष्टा तं भजन् निर्गुणो भवेत् इति वर्तते। इदानीं सामान्यरूपेण अस्य अर्थः कः इति एतदुच्यते। इदानीं एतदुक्तम् एतावत्पर्यन्तम् उक्तम् अस्माभिः। सगुणब्रह्म इत्यस्य यद्यपि जीवः इत्येव अर्थः, सगुणः इत्यस्य अर्थः कः? सत्वगुण रजोगुण तमोगुण सहितः इत्यर्थः। भगवतः विष्णोः सत्वगुण रजोगुण तमोगुण विहीनत्वं वर्तते। एवञ्च स तु निर्गुणः भवति। सकलगुणपरिपूर्णवान् आनंद औदार्यादि सकल सद्गुणपरिपूर्णवान् परन्तु निर्गुणः। एको सर्वव्यापी सर्वभूतान्तरात्मा साक्षी चेता केवलो निर्गुणश्च इति श्रुतिः वर्तते। साक्षी चेता केवलो निर्गुणश्च इति सर्वभूतान्तरात्मा इत्यादिकं सर्वमुक्तं तत्र। एको देवः सर्वभूतेषु गूढः सर्वव्यापी सर्वभूतान्तरात्मा इत्यादिकम् उक्तम्। एको देवः सर्वभूतेषु गूढः सर्वभूतगूढत्वम् अर्थात् सर्वभूत अन्तस्थितत्वं वर्तते। सर्वत्र व्याप्तत्वम् इति गुणः अत्रैव कथितः श्रुतौ। अनन्तरं किमुच्यते? एको देवः सर्वभूतेषु गूढः सर्वव्यापी सर्वभूतान्तरात्मा कर्माध्यक्षः कर्माध्यक्षत्वं वर्तते। परन्तु अन्ते पुनः साक्षी चेता केवलो निर्गुणश्च इति वर्तते। साक्षी चेता चैतन्यं वर्तते, केवलः सः अर्थात् सर्वेभ्यः अत्यन्तं भिन्नः निर्गुणश्च इत्यपि वर्तते। एवञ्च आरम्भे सगुणत्वं प्रतिपाद्य अन्ते निर्गुणः इति कथनात् अस्माकम् एतद् ज्ञायते। अत्र निर्गुणत्वं नाम सौन्दर्य औदार्य आनन्दादि गुणहीनत्वम् इति नार्थः। यथा अद्वैतमते उच्यते निर्धर्मकत्वं, यः कोऽपि धर्मः भगवते नास्ति इति यथा उच्यते तथा नार्थः। सः गुणवान् एव, परन्तु निर्गुणः इति तत्रैव कथनात् सत्वगुण रजोगुण तमोगुण विहीनः इत्येव अर्थः अस्माभिः स्वीकरणीयः। अत एव असद्वा इदमग्र आसीत् ततो वै सदजायत तदात्मानं स्वयं अकुरत इत्यारभ्य अर्थात् सूक्ष्मरूपेण ब्रह्मणि एतज्जगत् विलीनम् आसीत्।
असद्वा इदम् अग्र आसीत् इत्यस्य स एव अर्थः सृष्टिकारः पूर्वं प्रलयकाले स एव अग्र असद्वा इदम् अग्र आसीत् इत्यत्र असतः अस्तित्वं नास्ति असत् अग्र आसीत् इति कथम् उच्यते भोः असदित्यस्य यदि असदित्यस्य शशविषाणम् असत् इत्युच्यते शशविषाणम् असत् इत्युच्यते कुत्रापि शशविषाणं वर्तते इति शब्दप्रयोगः भवितुम् अर्हति वा शशविषाणः अत्र अस्ति इति वक्तुं न शक्यते यतः शशविषाणः असत् अस्ति इत्यस्य सन् इत्यर्थः तथा वक्तुमेव न शक्यते असतः सत्वं कथं भवति यदि सत्वं भवति चेत् असत् कथं भवति अतः तथा न वक्तव्यम् अतः अस्माभिः अत्र असत् शब्दस्य अन्यार्थः स्वीकृतः शशविषाणं गगनकुसुमं यथा असत् भवति तद्वदिति नार्थः अतः असदित्यस्य सूक्ष्मत्वम् इत्यर्थः इदमग्र आसीत् ततो वै सदजायत इत्यत्र अनन्तरं पूर्वं सूक्ष्मरूपेण इयं प्रकृतिः अथवा इदं जगत् भगवतः विष्णोः उदरे एव आसीत् सूक्ष्मरूपेण प्रलयकालेपि आसीत् परन्तु सूक्ष्मरूपेण आसीत् अस्वतन्त्ररूपेणापि आसीत् इत्यर्थः असत् इत्यस्य सूक्ष्मरूपेण अस्वतन्त्ररूपेणापि तत् जगदासीत् अनन्तरं सूक्ष्मम् अनन्तरं स्थूलविश्वं समुत्पन्नं ततो वै सदजायत इत्यस्य ब्रह्मणः सकाशात् यदा ब्रह्मा अर्थात् विष्णुः सृष्टिं कर्तुम् ईहते सृष्टिं कर्तुं सः यदा इच्छां कृतवान् तदानीं पुनः इदं विश्वं समागतं पुनः तत्र अयमेव प्रश्नः भवति इदं विश्वं कथं स्रष्टुं शक्नोति सः भगवान् विष्णुः यदि किमपि नास्ति चेत् अतः सूक्ष्मरूपेण स्थितस्यैव स्थूलरूपता आपादनमेव सृष्टिः इत्यर्थः न पुनः असतः वस्तुनः सृष्टिः इति न भवति अतः स्थूलत्व आपादनमेव एवञ्च स्थूलरूपं जगत् भगवता सृष्टम् अनन्तरं किमुक्तं सदजायत तदात्मानं स्वयम् अकुरत इत्यादि यदा ह्येवैष एतस्मिन् अदृश्ये अनात्मे इत्यादिकं तत्र लिखितं वर्तते अत्र वाजसनेयके एतत्सर्व आत्मा वा इदमग्रे आसीत् नान्यत् किञ्चन मिषत् स ईक्षत लोकान्नुसृजा इति एतदत्रैव किल तद् पूर्वस्मिन् सूत्रे वर्तते तनिष्ठस्मिन् अत्र एवञ्च अत्र अस्याः श्रुतेः अभिप्रायः कः इति चेत् एवञ्च भगवान् विष्णुः एक एव आसीत् इत्यर्थः अन्यत् सर्वम् अस्वतन्त्ररूपेण सूक्ष्मरूपेण भगवति विष्णौ एव विलीनम् आसीत् इत्यर्थः अनन्तरं चित्शक्तियुक्तः सः एव सूक्ष्मं यत् जगदासीत् तत् स्थूलं जगत् अर्थात् स्थूलरूपेण इदं जगत् अनन्तरं भगवतः विष्णोः व्यापारेण स्थूलरूपतां गतम् अभिव्यक्तम् इत्यर्थः अपि च सः प्रकाशस्वरूपः भवति कः भगवान् विष्णुः अतः सः प्रकाशस्वरूपः अर्थात्
साक्षात् भगवान् विष्णुः स्वयं तत्र यदा सृष्टिं कृतवान् भगवान् विष्णुः तदा स्वयं सोपि ब्रह्मापि सः चैतन्यादिशक्तियुक्तः सन् स्वयमपि स्थूलं यत् जगत् आसीत् तत्र स्थूलजगति च स्वयं सः प्रकटयामास इत्यर्थः। अतः श्रुतिः या वर्तते तस्याः आरम्भे एतदुक्तं यदा ह्येवैष एतस्मिन् उदरम् अन्तरं कुरुते अथ तस्य भयं भवति इति इत्यादिकं तत्र लिखितम्। अर्थात् अस्य अर्थः कः? यदा सः ज्ञानकर्ता प्रमाता जीवद्रष्टा स्वर्गादि भोग्यवस्तुभ्यः सः पृथक् वर्तते। अर्थात् स्वर्गादिकं प्रयोजनभूतं स्वर्गादिकं फलं भवति। तस्य भोक्ता कः? तस्य जीवद्रष्टा भोक्ता सः अनिर्वाच्यः संपूर्णरूपेण सः शब्दानाम् अगोचरः एवं परप्रकाशरहितः अर्थात् स्वयं प्रकाशवान् वर्तते। एतत् सर्वं परमात्मनः धर्माः। अतः यः जीवः एतादृश परमात्मनि एकान्तिकभक्तिं यः जीवः करोति तस्य अभयम् उपलभ्यते। कस्य? जीवस्य। यः जीवः तदेव उक्तम् आरम्भे एतदेव उक्तं ज्ञानकर्ता जीवद्रष्टा जीवः वर्तते सः जीवः एतादृशपरमात्मनि ऐकान्तिकभक्तिं यदि प्रदर्शयति तदानीं विष्णोः सकाशात् सः अभयं प्राप्नोति इत्युच्यते। तदेव अत्र श्रुतौ तदेव उक्तम्। अनन्तरं सः अभयं प्राप्नोति अर्थात् सः मुक्तो भवति इत्यर्थः। अस्मात् संसारात् भयं नाम संसारभयं तस्मात् मुक्तो भवति सः। अतः अपि च जीवः श्रुतिवाक्यम् एवं वर्तते अत्र टीकायाम् एतत् सर्वं तथैव लिखितं वर्तते। तदपि इदानीमेव अहं पठामि यतः पुनः पठनं मास्तु इति। तत्र ब्रह्मैव आसीत् इति सूक्ष्मरूपेण तज्जगदासीत् तत्पुनः ब्रह्मैव आसीत् पूर्वं तस्मिन् विलीनमासीत्। किम् एतज्जगत् कथं विलीनमासीत्? सूक्ष्मरूपेण विलीनमासीत्। ततो असतः अर्थात् सूक्ष्मात् ब्रह्मणः सत् स्थूलं जगत् अजायत। ब्रह्मणः सकाशात् सृष्ट्यनन्तरं सद् अजायत इत्यस्य स्थूलं जगद् उत्पन्नम् इत्यर्थः। तद् ब्रह्मैव स्वयम् आत्मानम् अकुरुत। अर्थात् सूक्ष्मं चिदचित्शक्त्युपेतं स्वं स्थूलं चित्शक्त्युपेतं सद् जगद्रूपम् अरचयत इति अर्थः अस्य। एवञ्च
स्वयमात्म तत् स्वयम् आत्मानमकुरत इति वर्तते। चिच्छक्त्युपेतं सूक्ष्मं यद् वर्तते तदानीं यदा स्थूलताङ्गतम् इदं जगत् तदानीम् एव स्वयमपि स्थूलतां स्वीकृत्य अस्मिन् जगति भगवान् अपि वर्तते। अर्थात् स्थूलं सत् जगद्रूपम् अरचेत इत्यस्य चिच्छक्त्युपेतम् इत्यर्थः। चितिशक्तौ धर्मभूतं ज्ञानं विकासः स्थौल्यम् अदे तदेव उच्यते। स्थौल्यं नाम किं? ज्ञानविकासः एव स्थौल्यम् इत्यर्थः। अचितितु अचितिस्थौल्यं नाम किम्? अर्थात् जडवस्तुनि स्थौल्यं नाम किम्? महत्त्वप्राप्तिः इत्यर्थः। महदादि अवस्था अथवा यदा ह्येव एतस्मिन्नुदरमन्तरं कुरुते इत्यादिकं वर्तते। अत्र एषः प्रमाता कः? प्रमाता कः भवति? जीवः भवति। एतस्मिन् इति वर्तते। एतस्मिन् इत्यस्य अर्थः कः? परमात्मनि इत्यर्थः। तादृशपरमात्मा कीदृशः इति चेत् अदृश्ये इति दृश्यभिन्ने द्रष्टरी इत्यर्थः। अनात्मे इति वर्तते। आत्म्यं नाम किम्? आत्म्यं नाम आत्मनः योग्यम् आत्म्यं भवति। अर्थात् स्वर्गादि भोग्यं वस्तु भवति। आत्म्यम्। अनात्म्यं नाम किं? तद्भिन्न भोक्तरी। अनात्मे तद्भिन्ने भोक्तरी इत्यर्थः। अनिरुक्ते इति वर्तते। निरुक्तम् अनिरुक्तम्। अनिरुक्ते इत्यस्य शब्देन अकथिते इत्यर्थः। अर्थात् शब्दवाच्यत्वविहीने इत्यर्थः भवति। तस्य पुनः अर्थः कः इति चेत् भगवती गुणानाम् आनन्त्यात् साकल्येन अवक्तृत्वम् इत्यर्थः। पूर्णरूपेण गुण आनन्त्यात् कृष्णनिर्वचन अगोचरे इत्यर्थः। कृष्ण इत्यस्य साकल्यम् इत्यर्थः। साकल्येन अर्थात् भगवतः यत् स्वरूपं वर्तते अनन्तगुणपरिपूर्णत्वं भगवतः स्वरूपं भवति। एवञ्च येन केन यः कोऽपि पुरुषः येन केनापि शब्देन वा अथवा येन केनापि रूपेण वा सः भगवतः पूर्णं स्वरूपं शब्दैः निरूपितम् अशक्यो भवति। पूर्णरूपेण भगवतः स्वरूपं शब्देन प्रतिपादयितुं न शक्यते इत्यर्थः। अतः कृष्णनिर्वचन अगोचरे इति वर्तते। अलयनं न अनिलयने इति वर्तते। अनिलयने इत्यस्य निलयविहीनः इत्यर्थो वा इति चेत् तथा न। अनिलयने इत्यस्य निलयनं नाम प्रकाशः। तद्रहिते इत्यर्थः। अर्थात् स्वयं प्रकाशमाने इत्यर्थः। प्रकाशरहितः इत्यस्य अर्थः कः इति चेत् प्रकाशरहितः इत्यस्य स्वयं प्रकाशस्वरूपः भगवान् विष्णुः। अन्यैः अन्यवस्तुभिः प्रकाश्यः न भवति भगवान् विष्णुः। अतः प्रकाशः तद्रहिते अर्थात् स्वप्रकाशत्वम् इत्यर्थः। परप्रकाश्यत्वं नास्ति, स्वप्रकाशत्वम् इति वक्तव्यं भवति। तदेव अत्र स्वयं प्रकाशमाने इति अत्र लिखितम्। अनन्तरं पुनः अभयप्रतिष्ठां विन्दति इत्यादिकं। प्रतिष्ठां नाम किम् इत्यस्य स्थितिम् इत्यर्थः। तत्र स्थितिम् इत्यर्थः। अनन्तरं पुनः ऐकान्तिकीं स्थितिं नाम किं? जीवः तस्मिन् भगवति यदा स्थितिं प्राप्नोति इत्यस्य अर्थः कः इति चेत् जीवः यदा
भगवति प्रतिष्ठां नाम स्थितिं प्राप्नोति अर्थात् ऐकान्तिकीं भक्तिं यदा करोति इत्यर्थः तदा किं भवति तस्य अभयं भवति अभयंगतो भवति इत्युक्तम् अभयं तद्धेतुत्वात् इति लिखितम् अतः अभयं प्रति कारणं किं भक्तिः इत्यर्थः एवञ्च अभयंगतो भवति इत्यस्य अर्थः कः विमुच्यते इत्यर्थः अनन्तरं पुनः तत्रैव श्रुतिमध्ये एवं वर्तते अनिरुक्ते अनिलयने अभयं प्रतिष्ठां विन्दते अतसो अभयंगतो भवति इत्यादिकम् उक्तम् यदा ह्येव एष एतस्मिन् उदरम् अन्तरं कुरुते अत तस्य भयं भवति इति उच्यते पुनः तदेव उच्यते अभयंगतो भवति यदा ह्येव एषः जीवः अयमेव इति अर्थात् सः मुक्तो भवति यदा अयं जीवः यदा ह्येव एष जीवः एतस्मिन् उदरम् अन्तरं कुरुते इति वर्तते अस्य अर्थः कः इति अत्रैव लिखितम् अतः उच्यते अत्र यदा ह्येव एषः जीवः उदरम् अन्तरं कुरुते इत्यस्य यदि अयं जीवः अनिरुक्ते अनिलयने भगवती ऐकान्तिकभक्तिं प्रदर्शयति तर्हि मुक्तो भवति यदि अयमेव जीवः उदरम् अन्तरं कुरुते उदरं नाम किम् उदरं नाम अल्पम् इत्यर्थः अस्माकमपि उदरम् अल्पं भवेत् अतः उदरम् अन्तरं कुरुते अल्पमपि विद्वेषं भगवती यदि करोति इत्यर्थः अथवा अन्तरम् इत्यस्य विच्छेदं यदि विच्छेदं करोति अर्थात् भगवन्तं यदि अल्पमपि जहाति कपटं करोति इत्यादिकं वञ्चनं करोति इत्यर्थः यदि उदरमन्तरं कुरुते तदानीं किं भवति परिनिष्ठितस्य ऐकान्तिकभक्तस्य न स गौणः इति सः औपनिषत् समाख्यया वेदे दृष्टः एतत् सर्वम् अनन्तरम् उच्यते अस्य अर्थः कः इदानीं यदा अयं जीवः किञ्चिदपि व्यवधानं करोति अर्थात् भगवतः विमुखो यदि भवति भगवतः यदि बहिर्मुखो भवति तदानीं तस्य पुनः भयमागच्छति अतसो भयंगतो भवति इति वर्तते अतः अनन्तरं तस्य भयम् आगच्छति भयं नाम किं भयं नाम अयं संसारः एव महद्भयं संसारबन्धनमेव अतीव भयं भवति तद्भयं तस्य भवति एवं रूपेण प्रपञ्चातीतः वर्तते कः भगवान् विष्णुः प्रपञ्चातीतः वर्तते वेदवाच्यः सः अनन्तरं सर्वस्यापि विश्वस्य अयं कर्ता वर्तते एतादृश परमेश्वरे यः भक्तिं करोति जीवः सः मुक्तिं प्राप्नोति मुक्तेः सम्बन्धं सः प्राप्नोति इत्यर्थः अतः एतत् सर्वं श्रुतौ उक्तम् एतादृश भगवतः सम्बन्धः यदा जीवस्य भवति तदानीम् अयं जीवः मुक्तो भवति इति अत्र उच्यते अतसो अभयंगतो भवति इति स्पष्टं सः मुक्तो भवति इति उच्यते यदि अतः अत्र यदि सः परमात्मा सः सगुणः इति यदि उच्यते अर्थात् सत्वगुण रजोगुण तमोगुण विशिष्टः सः इति यदि अस्माभिरुच्यते तर्हि तादृश भगवती
तादृश सगुण भगवती अर्थात सत्वगुण रजोगुण तमोगुण युक्ते पुरुषे यदि अस्माभिः भक्तिः क्रियते तर्हि कथं वा अस्माकं मोक्षः उपलभ्यते। अतः अत्र श्रुतौ सुस्पष्टम् एतदुक्तम् अनिरुक्ते अनिलेने अनात्मे अभयप्रतिष्ठां विन्दति इत्यादिकं सर्वम् उक्तम्। अतः यः तादृशपरमात्मनि भगवती भक्तिं करोति तस्य मोक्षो भवति। यः तस्मात् दूरं गच्छति सः पुनः संसारे बध्नाति इति कथनात् तस्य गौणत्वं न वक्तव्यम्। सः परमात्मा मुख्य एव सकलगुणपरिपूर्णः दोषातिदूरः भगवान् विष्णुरेव, अन्यः गौणः न भवति इति कथयितुम् एतत् सर्वम् अस्माभिः इदानीं प्रपञ्चितम्। अतः निर्गुणः परमात्मा इत्यस्य अर्थः कः? सत्वगुण रजोगुण तमोगुण विहीनः सः अतः तदेव उच्यते। यदि सगुणः आत्मा तत्र उच्यते न निर्गुणः इति यदि कथ्यते तर्हि तस्य भक्तस्य पुनः मुक्तिकथनम् असङ्गतं स्यात्। यतः सगुणब्रह्मणः उपासनेन कथं वा मुक्तिः सिद्ध्यति? अत्र मुक्तिकथनादेव जीवस्य तत्र सगुणब्रह्मणः स्वीकारः न भवेत् इत्यर्थः। निर्गुणपरमात्मा वर्तते एवञ्च तस्य पुनः तस्य परमात्मनः पुनः आश्रयेण तस्मिन् परमात्मनि यदि भक्ति क्रियते तर्हि तद्वारा भक्तिद्वारा तस्य मोक्षः उपलभ्यते इति शास्त्रेषु वारं वारं कथितं वर्तते। अपि च श्रीमद्भागवतेऽपि एवमेव उक्तम्। हरिर्हि निर्गुणाः इत्यादिषु दशमस्कन्धे पुनः निर्गुणपतसे गौणत्वे अत्र भाष्येऽपि एतदेव सुस्पष्टम् उक्तम् इति। प्रपञ्चा अतीते वेदवाच्ये विश्वकर्तरि तस्मिन् परब्रह्मणि परिनिष्ठितस्य विमुक्तिकथनात् न स गौणः। अतः प्रपञ्चातीतः भगवान् विष्णुः सकल वेदैश्च सर्वैरहमेव वेद्यः इति सकलवेदवाच्यत्वं भगवति वर्तते, विश्वकर्तृत्वं भगवति वर्तते। तस्मिन् परब्रह्मणि परिनिष्ठितस्य अर्थात् भक्तियुक्तस्य एकान्तभक्तिं यः करोति तादृशभक्तस्य विमुक्तिः भवति, मोक्षः उपलभ्यते, संसारबन्धनात् सः मुच्यते इति कथनात् न स गौणः। अतः अत्र यः परमात्मा अस्माभिः स्वीकृतः जगज्जन्मादिकारणत्वम् इति अथातो ब्रह्मजिज्ञासा इत्यस्मिन् सूत्रे ब्रह्मशब्दस्य निर्गुणब्रह्म इत्येव स्वीकृतम्, न पुनः सगुणब्रह्मणः जिज्ञास्यत्वम् उक्तम्। अपि च जन्माद्यस्य यतः इत्यत्रापि जगज्जन्मादिकारणत्वं कस्य प्रतिपादितम् इति चेत् निर्गुणस्य इत्यस्य सत्त्वगुणरजोगुणतमोगुणरहितस्य सकलसद्गुणसहितस्य दोषाधिदूरस्य विष्णोरेव तत्र जगज्जन्मादिकारणत्वं कथितं। तथैव तत्त्वसमन्वयात् एवं शास्त्रयोनित्वात् इत्यत्र सर्वत्रापि गौण आत्मनः स्वीकारः न भवेत्। यदि गौण आत्मनः स्वीकारः भवति तर्हि मुक्तिकथनम् असङ्गतं भवति इति अत्र भाष्ये उक्तं। तस्मिन् परब्रह्मणि परिनिष्ठितस्य विमुक्तिकथनात् न स गौणः। अतः गौण आत्मनः तल्लक्षणम् उक्तम् इत्यादिकं मास्तु। तस्य गौणत्वे
तद्भक्तस्य मुक्तिः न भूयात्। यदि गौण आत्मनि भक्तिः यदि क्रियते तर्हि कथं वा तस्य मुक्तिर्भवति। अतः मुक्तिः न भूयात्। निर्गुण परमात्मा तस्यानुवृत्त्या मोक्षः तदेव उच्यते। परमात्मा यः वर्तते सः निर्गुणः, अर्थात् सत्वगुण रजोगुण तमोगुण विहीनः सः विष्णुः इति अस्माकम् अभिप्रायः। तादृश परमात्मा तस्य अनुवृत्त्या तस्मिन् भक्तिं विधाय भक्तः मोक्षं प्राप्नोति इति स्मर्यते। कुत्र? स्मृतौ अपि उक्तं। न केवलम् अस्मिन् विषये श्रुतिः प्रमाणमित्युच्यते, स्मृतिरपि एतदेव उच्यते। कुत्र उच्यते? भागवते, श्रीमद्भागवते दशमस्कन्धे एतदुक्तं। हरिर्हि निर्गुणः साक्षात् पुरुषप्रकृतेः परः स सर्वदृक् उपद्रष्टा तं भजन् निर्गुणो भवेत् इति उक्तं। हरिर्हि निर्गुणः साक्षात्, साक्षात् श्रीहरिः निर्गुणः अर्थात् माया उपाधिना रहितः, अर्थात् सत्वगुणरजोगुण तमोगुण विहीनः वर्तते सः हरिः। अपि च अनन्तरं अनन्तरं हरिर्हि निर्गुणः साक्षात् पुरुषः प्रकृतेः परः, प्रकृतेः सकाशादपि अत्यन्तम् उत्तमः वर्तते सः विष्णुः। यद्यपि द्विविधा प्रकृतिर्वर्तते अस्माकं मते। एका प्रकृतिः चित् प्रकृतिः, अपरा प्रकृतिः जड प्रकृतिः। जड प्रकृतिः प्रकृतिः इति अत्र अस्माभिरुच्यते, परन्तु अत्र प्रकृतेः परः इत्यस्य अर्थः कः? हरिः निर्गुणः पुरुषः, निर्गुणः साक्षात् पुरुषः प्रकृतेः परः इति उक्तं। प्रकृतेः परत्वं नाम प्रकृतिः नाम एतादृश या प्रकृतिर्वर्तते तस्याः अभिमानिनी भवति लक्ष्मीः, तस्याः अपि उत्तमः परः श्रेष्ठः कः? विष्णुः इत्यर्थः। तदेव उच्यते लक्ष्मीकान्त समन्ततोऽपि कलयन् नैव ईशितुः ते समं पश्यामि। यतः लक्ष्म्याः अपि अयम् उत्तमः इत्यर्थः। अम्बरिणी सूक्तेऽपि अहं रुद्रे बिर्वसोभिश्चराम्यहम् आदित्यैरुतविश्वदेवैः अहं मित्रवरुणो बाभीवर्म्यहमिन्द्राग्नि अहमश्विनो भा इत्यादि अम्बरिणी सूक्तेऽपि लक्ष्मीः स्वसामर्थ्यं सर्वं प्रकटयति। सः ब्रह्माणमपि स्रष्टुम् अहं समर्थः इति लक्ष्मीः वदति। अनन्तरं किं वदति? मम योनिरप्सु अन्तः समुद्रे इति वदति। परन्तु एतत् सर्वं यं ऋषिस्थाने यं पुरुषं नियोजयितुम् अहमिच्छामि तं ऋषिं तनोमि, ऋषिं करोमि, तं ब्रह्माणं करोमि, तं बुद्धिमन्तं करोमि इत्यादिकं सर्वम् उक्त्वा मम योनिः अप्सु अन्तः समुद्रे इति उक्तम्। परन्तु मम कारणं भवति कश्चित् पुरुषः, सः समुद्रे शेते। अतः अन्तःसमुद्रवत्वं भगवतः विष्णोः लक्षणम्। एवञ्च क्षीरसागरे सः तत्र शेते। अतः सः पुरुषः मां प्रतिपि कारणं भवति इति स्वतः लक्ष्मीः वदति। अतः अत्र साक्षात् पुरुषः प्रकृतेः परः इत्युक्तम्। प्रकृतेः अपि सः उत्तमः वर्तते। एवञ्च सः सर्वदृग् उपद्रष्टा तं भजन् निर्गुणो भवेत् एतद् उच्यते। सः यः वर्तते भगवान् हरिः वर्तते सः सर्वदृक् सर्वज्ञः, सर्वं जानाति सः, अतः सः सर्वज्ञः इत्यर्थः। तदेव अत्रापि उक्तं। तत्र प्रकृतेः परः इत्यस्य अर्थद्वयं लिखितं। प्रकृतेः अर्थात्
उपादितः परः इति एकः अर्थः टीकायाम् एवम् उक्तम् उपादेः परः अर्थात् प्रकृतिः उपाधिः भवति तस्मादपि परः इति एकः अर्थः अपरश्च तद्धर्मैः असंस्पृष्टः इत्यर्थः अर्थात् प्रकृतिमध्ये ये धर्माः सन्ति तैः धर्मैः अयम् असंस्पृष्टः अर्थात् जाड्यादिगुणाः भगवती न सन्ति इत्येकः अर्थः प्रकृतिमध्ये विद्यमानाः गुणाः सत्त्वगुण रजोगुण तमोगुणाः तैः गुणैः अपि अयं परमात्मा हरिः असंस्पृष्टः इति भागवतं वदति अनन्तरं स्वतन्त्र स्वतन्त्र तत्र किमपि लिखितं सः तदेव उक्तं तत्र कश्चन किमपि लिखितं वर्तते सर्वदृक् प्रकृतेः परः सः सर्वदृक् उपद्रष्ट तं भजन् निर्गुणो भवेत् सः निर्गुणः निर्गुणत्वं कथम् इत्यस्य स्वतन्त्रेण निर्गुणः सः अर्थात् अन्यस्य वराद्वा अथवा अन्यस्य इच्छया वा अयं निर्गुणः नैव सञ्जातः सः स्वतन्त्रः स्वतः सः निर्गुणः वर्तते अन्येषाम् अनुग्रहेण निर्गुणत्वं तस्य न आगतं किन्तु स्वयं सः सर्वदा सः निर्गुणः एव तत्र हेतुः साक्षादेव पुरुषः ईश्वरः इत्यर्थः यतः सः पुरुषः सः ईश्वरः सर्वेषां प्रति अयमेव नायकः ईश्वरः इत्युच्यते अस्माभिः मध्वाचार्यैः अन्यत्र उच्यते ईश्वरः इत्यस्य अर्थः कः ईशेषु वरः ईश्वरः शिवोऽपि ईशः ब्रह्मा अपि ईशः भवति गणेशोऽपि ईशः इत्युच्यते विद्यायाः ईशः गणेशः गणेशः इति तत्रैव वर्तते गणानाम् ईशः इति अतः ईशेषु वरः ईशाः इति लोके ये प्रसिद्धाः सन्ति तेषु वरः उत्तमः श्रेष्ठः सः ईश्वरः कः विष्णुः हरिः इत्यर्थः तदेव उच्यते प्रकृतेः परः सः सर्वदृक् उपद्रष्टा तं भजन् निर्गुणो भवेत् अतः साक्षात् पुरुषः इति उक्तं साक्षादेव पुरुषः सः ईश्वरः न तु प्रतिबिम्बवत् व्यवधानेन इत्यर्थः साक्षादीश्वरः इत्यस्य अयमर्थः लिखितः प्रतिबिम्बवत् व्यवधानेन इति न ईश्वरत्वं तस्य साक्षादेव इत्यस्य अर्थः कः प्रतिबिम्बः भवति प्रतिबिम्बः कथं जायते इति चेत् यदि मध्ये उपाधिर्भवति तर्हि प्रतिबिम्बस्य उत्पत्तिः एवञ्च व्यवधानेन प्रतिबिम्बे गुणाः समागच्छन्ति परन्तु भगवती तथा नास्ति अव्यवधानेन व्यवधानं किमपि नास्ति स्वयं भगवती हरौ गुणाः सन्ति अतः सः स्वयं ईश्वरः न तु प्रतिबिम्बवत् व्यवधानेन इत्यर्थः अत एव सर्वेषां शिवादीनां दृक्ज्ञानमस्मात् तादृशः सन् उपद्रष्टा तदादि साक्षी भवति इति लिखितम् अत एव उत्तरत्र यः शब्दः वर्तते तस्य शब्दस्यापि अनेन व्याख्यानं कृतम् अत एव सः सर्वदृक् इति सर्वदृक् इत्यस्य सर्वज्ञः इत्यर्थः वर्तते अपि च सर्वेषां शिवादीनां ब्रह्मादीनां शिवादीनां दृक् ज्ञानं यस्मात् भवति सः सर्वदृक् इति विग्रहवाक्यं विधाय ब्रह्मादीनामपि ज्ञानप्रदाता अयमेव हरिः
अतः सः साक्षात् सः पुरुषः प्रकृतेः अपि लक्ष्म्याः अपि सः उत्तमः परः जाड्यादिगुणविहीनः। अतः सर्वदृग् इत्यस्य सर्वज्ञः सर्वं जानाति इति एकः अर्थः। सर्वदृग् इत्यस्य सर्वेषां दृक् यस्मात् भवति सः सर्वदृक् ब्रह्मादीनां ज्ञानप्रदाता इत्यर्थः। सर्वेषामपि सैव ज्ञानदाता भवति इति अर्थः। तन्न उपदृष्ट तदादि साक्षी भवति। उपद्रष्टा इत्यस्य किं? साक्षी भवति। तत्र तत्र स्थित्वा तदन्तस्थित्वा तत्कार्यकारित्वं तदेव उक्तं भागवते एव ब्रह्मणि ब्रह्मरूपोऽसौ शिवरूपी शिवे स्थितः एक एव महाशक्तिः कुरुते सर्वमञ्जसा इति। ब्रह्मणि ब्रह्मरूपेण भगवान् हरिरेव तत्र स्थित्वा जगत्सृष्ट्यादिकं करोति। शिवे शिवरूपतां स्वीकृत्य तस्मिन्नेव स्थित्वा जगतः संहारं करोति। अतः सः साक्षी भवति। अतः सन् उपद्रष्टा इत्यस्य अर्थः कः? सः साक्षी इत्यर्थः। साक्षात् पुरुषः अतः सः साक्षी भवति। तस्य भजन् निर्गुणः गुणातीत फलभाग् जनः भवेत्। तदेव उच्यते तं भजन् निर्गुणो भवेत् इति वर्तते। तं भजन् तादृशं भगवन्तं हरिं भजन् अर्थात् तस्मिन् भक्तिं विधाय अयं जीवः भक्तः निर्गुणब्रह्मस्वरूपतां गच्छति। अर्थात् पूर्ण तदैक्यं गच्छति इति नार्थः। तत्स्वरूपतां गच्छति इत्यस्य निर्गुणो भवेत् इति भागवते एव उक्तं। निर्गुणो भवेत् इत्यस्य अर्थः कः? गुणातीत फलभाग्जनो भवेत् इत्येव अर्थः। गुणातीत फलभाग् इति टीकायां लिखितं। गुणातीत फलभाग्जनो भवेत् इत्यस्य अर्थः गुणातीत फलं नाम किं? यस्मिन् सत्त्वगुणरजोगुणतमोगुणाः न भवन्ति तादृशं फलं सः प्राप्नोति इत्यर्थः। अर्थात् मोक्षं प्राप्नोति इत्यर्थः। मोक्षे पुनः सत्त्वगुणरजोगुणतमोगुणानाम् अस्तित्वं नास्ति। अतः भजन् निर्गुणो भवेत् इत्यस्य अर्थः कः इति चेत् गुणविहीन मोक्षं सः प्राप्नोति इत्येकः अर्थः। अथवा निर्गुणः साक्षात् कः भवति? एतावत्पर्यन्तम् अस्माभिरुक्तं निर्गुणो नाम साक्षात् भगवान् हरिः इति। अयं भक्तः तादृश हरिं भजन् निर्गुणो अयमपि निर्गुणो भवति इत्यस्य तत्सारूप्यं गच्छति इत्यर्थः। तत्सायुज्यं गच्छति। सारूप्यं सायुज्यं सालोक्यम् इति मोक्षे भेदाः भवन्ति। अतः तत्सायुज्यं गच्छति अर्थात् तल्लोकं प्राप्नोति इत्यर्थः। एवञ्च स सर्वदृक् उपद्रष्टा तं भजन् निर्गुणो भवेत् इति श्रीमद्भागवते उक्तम् इति टीकायां यल्लिखितं तदपि सर्वम् अस्माभिः पठितम्। एतत् सर्वम् उक्तम्। अनन्तरं किम् उच्यते इदानीम्? ओम हेयत्वावचनाच्च ओम इति सूत्रम् अत्र समागतम्। गौणश्चेत् न आत्मशब्दात् ओम तन्निष्ठस्य मोक्षोपदेशात् इत्यपि उक्तम्। एवञ्च तन्निष्ठस्य मोक्षोपदेशात् इति सूत्रस्य अर्थः इदानीं स्फुटम् अभिव्यक्तः। तन्निष्ठस्य निर्गुणनिष्ठस्य मोक्षोपदेशात् मोक्षः भवति इति उपदेशः कृतः। अतः अत्र अस्माभिः सगुणब्रह्मणः विचारः करणीयः अथवा सगुणब्रह्मणः जगज्जन्मादिकारणत्वं लक्षणम् उक्तम् इत्यादिकं न कथनीयम् इत्यर्थः। इदानीं
ಹೇಯತ್ವಾವಚನಾಚ್ಚ ಇತಿ ಉತ್ತರತ್ವಸೂತ್ರಂ ವರ್ತದೆ. ಯದ್ಯಸೌ ಜಗತ್ಕರ್ತಾ ಗೌಣ ಸ್ಯಾತ್ ತರ್ಹಿ ಸಾಧನ ಉಪದೇಶ ಸಾಧನ ಉಪದೇಶಿಷು ವೇದಾಂತವಾಕ್ಯೇಷು ಸ್ತ್ರೀಪುಂಸಾದೇಹಿ ಇವ ಹೇಯತ್ವಂ ಬ್ರೂಯಾತ್ ನ ಚ ಏವಮಸ್ತಿ. ಕಿಂ ಗುಣಹಾನಾಯ ಮುಮುಕ್ಷುಭಿಃ ಉಪಾಸ್ಯಃ ಸಹ ಕೀರ್ತ್ಯತೆ ತದ್ಭಿನ್ನಸ್ಯ ತು ಗೌಣಸ್ಯ ತದುಚ್ಯತೆ ಅನ್ಯಾವಾಚೋ ವಿಮುಂಚತ ಇತಿ. ಏತತ್ ಸರ್ವಂ ಅತ್ರ ಹೇಯತ್ವ ಹೇಯತ್ ಓಂ ಹೇಯತ್ವ ವಚನಾಚ್ಚ ಓಂ ತದೇವ ಉಕ್ತಂ ಅತ್ರ. ಅಸ್ಯ ಸೂತ್ರಸ್ಯ ಅರ್ಥಃ ಕಃ? हे वचनाच्च इति वर्तते. च यदि शब्दवाच्य ब्रह्म अत्र उच्यते यद्यसौ जगत्कर्ता गौण स्यात्. भाष्ये उक्तं जन्माद्यस्यतः इत्यादि सूत्रेषु जगज्जन्मादिकारणत्वं ब्रह्मणः लक्षणम् इति उक्तं. यदि तद्ब्रह्म सगुणं ब्रह्म जगज्जन्मादिकारणत्वं कुत्र वर्तते? सगुणब्रह्मणि वर्तते, निर्गुणब्रह्मणि न इति यद्य उच्यते सः गौणस्य तर्हि साधन उपदेशिषु वेदान्तवाक्येषु स्त्रीपुंसादेरिव हेयत्वं ब्रूयात् न चेयमस्ति तदेव उच्यते. तत्र साधनं किं मोक्षसाधनं किम् इति उपनिषत्सु एतत् सर्वम् उच्यते. एवञ्च साधन उपदेशकरणत्वं वेदान्तवाक्येषु वर्तते. तत्र स्त्रीपुंसादेरिव हेयत्वं ब्रूयात् न च एवमस्ति. यथा वेदान्तवाक्येषु स्त्रीणां पुरुषाणां हेयत्वं यथा वर्णितं भवति तद्वत् भगवतः यदि सगुणब्रह्मणः यदि भवेत् सगुणब्रह्मणः जगज्जन्मादिकारणत्वं लक्षणम् इत्यद्युच्यते तर्हि हेयत्वं ब्रूयात् न च एवमस्ति. एवं हेयत्वं न उक्तम् इति उच्यते. तदेव अत्र उक्तं न च एवमस्ति. किं गुणहानाय मुमुक्षुभिः उपास्यः सः कीर्त्यते. तदेव अत्र लिखितं किमिति सगुणब्रह्म तस्य सगुणब्रह्म ओम हेत्वावचनाच्च ओम अत्र कश्चन व्यत्यासो भवति. पुनः श्वः ब्रूमः. ಆಯ್ತು ಸರ್, ನಮಸ್ಕಾರ ಸರ್. ಯಾಕಂದ್ರೆ ಇಲ್ಲಿ ಹೇಯತ್ವ ವಚನಾಚ್ಚ ಅಂತ ಸೂತ್ರ ಇದೆ. ನಮ್ಮಲ್ಲಿ ಓಂ ಹೇಯತ್ವ ಅವಚನಾಚ್ಚ ಓಂ ಅಂತ ಅಂತೀವಿ ನಾವು. ಸರಿ. ಇಲ್ಲಿ ಹೇಯತ್ವ ವಚನಾಚ್ಚ ಅಂತಿದೆ, ಓಂ ಹೇಯತ್ವ ಅವಚನಾಚ್ಚ ಅಂತ ನಾವು ಹೇಳೋದು. ಸ್ವಲ್ಪ ವ್ಯತ್ಯಾಸ. ಅದರಿಂದ ಅಂದ್ರೆ ಪದಚ್ಛೇದ ಏನ ಇಲ್ಲಿ ವ್ಯತ್ಯಾಸ ಆಯಿತು ಅಥವಾ ಇಲ್ಲದೆ ಹಂಗೇನೋ ಇಲ್ಲಿ ಅದು ಗೊತ್ತಾಗಲ್ಲ. ಈಗ ಓಂ ಹೇಯತ್ವ ಅವಚನಾಚ್ಚ ಓಂ ಅಂತ ನಮ್ಮ ಸೂತ್ರ, ಹೇಯತ್ವ ಅವಚನಾಚ್ಚ ಅಂತ ನಾವು ಹೇಳೋದು. ಅದಕ್ಕೆ ನಾಳೆ ಮೂಡೇ ಹೇಳ್ಬೇಕಂದೀಗ. ಆಯ್ತು ಸರಿ.
ಓಂ ಹೇತ್ವಾವಚನಾಚ್ಯ ಓಂ